वदन्तु किं वक्तव्यम्? दीर्घ वञ्चना अस्ति महोदय। भवता राज्ये विदेशितः आगतान् काश्चन नियमान् अस्माकम् उपरि संस्थापयन्ति। किमर्थम्? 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 यतो हि वयम् अधिपतेः उपरि अधिकारं पातुं योग्याः न स्मः। किमर्थम्? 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 इतोपि किमपि? आलनान्विते भिन्नः भोजनालयः। किमर्थम्? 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 युद्धे आघातितं भारतीयम् आरक्षकं गोलिका प्रहारः क्रियते। यतो हि स भवता कार्याय अर्हः न स्थास्यति। आंग्ल आरक्षकै बहुनिस्तारा प्राप्ता अस्माभ्यं न इति अन्यायः अस्ति। यतो हि भारतीयाः आरक्षकाः तथा च आरक्षकाश्च समानतायाः कृत्ये कार्यं कुर्वन्ति तर्हि तादृशमेव न्यायः किमर्थं न आचर्यते? किमर्थं न तादृशः न्यायः क्रियते? किमर्थं न तादृशः न्यायः क्रियते? अधिकारिणः अधिकमस्ति। एतादृशं तारतम्यं किमर्थम्? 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 भारतीयः आरक्षकः युद्धे प्राणान् त्यजति चेत् तस्य पत्नी पुत्रादयः निराश्रिताः भवन्ति। किमर्थम्? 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 वयं स्वकीयै पत्नी बालकै सह उटजेषु वसामः। किमर्थम्? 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 एका वार्ता। भारतस्य यस्मिन् कस्मिन्नपि प्रदेशे आरक्षकस्य एतादृशं वेतनं नास्ति यत् अस्माभिः युष्मभ्यं दीयते। जानाति, वयं पुनरपि ध्यानं दद्मः। Now go away. I said go away. भारतीय सैनिकों के साथ दोगला व्यवहार किया जाता था। उनके किसी भी बात को अहमियत नहीं दी जाती थी। जब चाहा उन्हें उन्हीं के लोगों के खिलाफ इस्तेमाल किया जाने लगा। उनके बीवी बच्चे किसी भी हाल में रहें, अंग्रेजों को इससे कोई मतलब नहीं था। वो व्यापारी बनकर आए थे और हर तरफ से केवल और केवल अपना फायदा बटोर रहे थे। राजा रजवाड़े जिसको जैसे चाहा, जिस भी नीति से चाहा, उन्होंने अपने काबू में कर लिया। तो वो थी झांसी की रानी लक्ष्मीबाई।
जय। अद्य सभायां सेनाध्यक्ष एलिसा उपस्थिता अस्ति। भवती जानाति खलु यत् झांस्याः विवादः भगवता डलहौजी महोदयस्य समीपे विचाराधीनः आसीत्। एतस्मिन् सम्बन्धे सेनाध्यक्षम् एलिशं मदीया प्रार्थना अस्ति यत् ते सूचयेयुः यत् झांस्याः विषये ईस्ट इंडिया संगठनस्य कः विचारः? वदतु एलिशा, कः विचारः? महाराज्ञः जय। अहं तस्य मान्यवरस्य निर्णयं महाराज्ञः सेवायां स्थापयन्नस्मि। अहं डलहौजी ईस्ट इंडिया संगठनस्य अधीनः भारतीयक्षेत्रस्य राज्यपालः सामान्यः उद्घोषयन्नस्मि। यत् न्यायिकस्य उचितस्य उत्तराधिकारिणः अभावात् झांस्याः संगठनस्य राज्यं मेलयन्तु इति। उत्तराधिकारिणः अभावः इदं किं वदति सेना अध्यक्ष एलिसः? किं भवान् द्रष्टुं न शक्नोति यत् झांस्याः सिंहासने स्वर्गीयस्य महाराज्ञ्याः दत्तक रूपेण स्वीकृता दत्तक पुत्रः विराजमानः वर्तते। महाराज्ञी महोदया जानाति यत् मया भवत्याः निवेदनं स्वानुशंसया सह सामान्य राज्यपालस्य समीपे प्रेषितमस्ति। सः मान्यवरः दत्तकपुत्रम् उत्तराधिकारिरूपेण न स्वीकरोति। अहं दुःखितोऽस्मि यत् भवत्याः निवेदनं निरस्तं कृतम्। तर्हि किं संगठन सर्वकारस्य स्वामी अस्माभिः सह कृता या सन्धि तामपि न मन्यते। महाराज्ञी महोदय, संगठन सर्वकारस्य निश्चयकमपि अन्यमेवस्ति। पेशवा महोदयस्य न्यायोत्तराधिकारिणः नानासाहेबस्य उस्लिस्मपि बलात्कृतं। महाराज्ञी महोदय, उस्लिस्मपि बलात्कृतं। किं संगठन सर्वकारः कञ्चित् नियमं न मन्यते? मया तस्य मान्यवरस्य निर्णयः महाराज्ञै श्रावितः। तर्हि गत्वा अस्माकं निर्णयम् अपि स्वकीयं स्वामिनं श्रावयतु सेनाध्यक्ष एलिसः। अहं वर्तमाने सर्वकारस्य समीपे आवेदनं प्रेषयिष्यामि, परन्तु स्वकीय आन्तरिकधाम झांसीं न दास्यामि। कस्मिंश्चिदपि मूल्येन न दास्यामि, न दास्यामि, न दास्यामि। तदा तस्य मनसि विराट संगमस्य विचारा प्रादुर्भूता। अरे सः तो वास्तविक हिंदू मुस्लिम जाते पक्षपाती अस्ति भ्राता, पक्षपाती अस्ति। इदानीं कुत्र हिंदू कुत्र च मुस्लिमः उभौ एव मर्दनाय पश्यन्नस्ति। दशहरायाः जलूसे भारतीयः आरक्षकः निषिद्धः इतोपि शृणोतु। मन्दिरेभ्यः मस्जिदेभ्यः ये ग्रामः दान रूपेण दत्ता
तत्र करस्य ग्रहणं भवनस्ति भ्रातः, ग्रहणं भवनस्ति। एतत्तु अंधकारमयः न्यायः वर्तते भ्रातः, न्यायः वर्तते। अंधा न्यायः अस्ति भ्राता, अंधा न्यायः। करस्तु वर्तते प्रतिवसन् सुरसाया मुखवत्। अरे भ्रातः शृणोतु, विदेशतः या नूतना गोलिका आनीतः, आरक्षकः यः तत्र दन्तैः कर्तयित्वा भुसुण्डुयां, तत्र स्निग्धता किमर्थमस्ति भ्रातः, किमर्थमस्ति? स्नेहिला गोलिका एतत्तु अहं प्रथमवारं शृण्वन्नस्मि भ्राता, प्रथमवारम्। आम् आम्, स्नेहिलः गोलिकः यत्र गोः शूकुरस्य च वशः निर्मितः अस्ति भ्रातः, योजति अस्ति भ्रातः, योजति अस्ति। अधर्मः अस्ति भ्रातः, अधर्मः। अन्यायः अस्ति भ्राता, अन्यायः अधर्मः अस्ति। इंक्लेब जिंदाबाद, इंक्लेब जिंदाबाद, इंक्लेब जिंदाबाद, इंक्लेब जिंदाबाद, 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 जिंदाबाद। पेशवा के जायज वारिस नाना साहब की पगड़ी ले ली। लक्ष्मीबाई के दत्तक पुत्र को उन्होंने वारिस मानने से इनकार कर दिया और जहां पर किले थे उनको सबको अपने कब्जे में कर हिंदुस्तान की जड़ें खोदना शुरू कर दिया। अगर हिंदुस्तानी सैनिकों ने आवाज उठाई तो उसे कुचलने को अंग्रेज हमेशा तत्पर रहे। मत छोड़ो तुम धीरज सैया, हाँ मत छोड़ो तुम धीरज सैया, कुछ काबू में रहो अज सैया, मोरे सैया, अज सैया जरा दो फुट पीछे रहो कि सैया जरा दो फुट पीछे रहो कि सैया जरा दो फुट पीछे रहो। भरी जवानी बन पड़ी मेरे मन में हड़बड़ी, भरी जवानी बन पड़ी मेरे मन में हड़बड़ी, नाजुक तन को करे तेरे इश्क की फुलझड़ी, नाजुक तन को करे तेरे इश्क की फुलझड़ी। हाँ देखने ले कोई जल्दी क्या है, हाँ देखने ले कोई जल्दी क्या है, कुछ दिन तुम भी सहो अज सैया, मोरे सैया, अज सैया जरा दो फुट पीछे रहो कि सैया जरा दो फुट पीछे रहो कि सैया जरा दो फुट पीछे रहो। दिल धड़के मन भड़के मोरा तन कांपे है थर थर, ओ मोरे सैया दिल धड़के है मन भड़के मोरा तन कांपे है थर थर। हाथ हटा लो मन भटका लो जरा धीर ठहरो जी बैठल, हाथ हटा लो मन भटका लो जरा धीर ठहरो जी बैठल। हाँ कट जाएंगे दुख के दो फुट, हाँ कट जाएंगे दुख के दो फुट, दो दिन बस चुप रहो अज सैया, मोरे सैया, अज सैया जरा दो फुट पीछे रहो जी सैया जरा दो फुट पीछे रहो जी सैया जरा दो फुट पीछे रहो। आम
किमिदम एते तु भारतीय सैनिकाः सन्ति। एते तु भारतीय सैनिकाः सन्ति। आम्, परन्तु एतेषां पादयोः बन्धनानि। हाय अल्लाह, किं कृतमितैः? विद्रोहिणः एते विद्रोहिणः वसावतिकानां गोलिकानां आङ्ग्लैः सह विवदः। 10 वर्षेभ्यः कारागारः। तदपि सहस्रमः एतेषां तु भाग्यमेव विपरीतमेव भवत् सखाय, विपरीतमेव भवत्। तुष्णिम्भव अहं पृच्छामि, यूयं किम् अकुर्वत्? युष्माकं गिरिवः शरणं नम्राभवत्, तथा चातागत्य हर्षं कुर्वन्ति। अयल्ला लज्जास्ति, युष्माकं पुरुषः लज्जास्ति। गच्छन्तु इतः। दुःखितास्मिन् युष्माकं रक्तमपि नाति उष्णं जातम्। एतादृशां परिस्थितौ आङ्ग्लानां ग्रासे पुष्टः। उत्थापयन्तु एतान् कार्डांशान् एवं च निर्गच्छन्तु इतः। सावधानः, यत्र करेपि अस्मिन् कोशे कालयानं स्यादः। गच्छन्तु इतः। वल्यान् धारयन्तु इतः। जय गिरिजाधीशा स्वामी जय गिरिजाधीशा त्वं मां पालय नित्यं त्वं मां पालय नित्यं कृपया जगदीशा ॐ हर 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 महादेव कैलाशे गिरिशिखरे कल्पद्रुमविपिने स्वामी कल्पद्रुमविपिने गुञ्जति मधुकरकुञ्जे गुञ्जति मधुकरकुञ्जे कुञ्जवने गहने ॐ हर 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 कोकिल पूजति खेलति हंसावन ललिता स्वामी हंसावन ललिता रचयति कलाकलापं रचयति टेस्ट मंदिर प्रवेशस्य भवतः कथं प्रवेशः समर्थः भवत्? किमर्थं दुष्ट? किमर्थं दुष्ट? किमर्थं? परंतु पुजारी महोदय किमर्थम महोदय? किमर्थं? दुष्ट, नराधम, पापी, गोसूकरस्य वशया निर्मिता गोलिका मुखेन उद्घाट्य प्रयोगं करोति। लज्जां कुरु। किमर्थं? गोसूकरेण निर्मित गोलिका मुखेन उद्घाट करोति, प्रयोग करोति। लज्जां करो। धिक्कारः।
इत्ये भगवतः सप्तम सिद्धोम यत् यावत् स्वजनम भूमिम आंग्लेभ्यः स्वतंत्रयं न करिष्यामि तावत् अहं सुखेन न भविष्यामि। तदर्थम् अहं स्वप्राणानपि दातुं सिद्धोऽस्मि। आक्षेपणम जननाम तिरस्कारः भारतीयैः आरक्षकैः असहनीयम् अभवत्। पुररक्षकः धनसिंहः एताभ्यः गोलिकाभ्यः विरुद्धे युद्धे विशिष्टां भूमिकां निर्वोढवन्। तथा गोसूकरस्य च वसावतीनां गोलिकानां प्रयोगस्य विरोधेन हिंदू मुस्लिमौ एकस्मिन् सूत्रे बद्ध्वा आङ्ग्लशासनं विरुद्धे स्थापितौ। स्थानेषु तेषां विरोधे जनसभाः अभवन्। जनतायाः आक्रोशः सैनिकाः विस्तृतः अपि गोलिकानां प्रयोगस्य निषेधम् अकुर्वन्। एतस्याम् एव पवित्रायां भूमौ यत्र भवन्तः अद्य वयं च स्वतन्त्रतायाः स्मः गृह्णन्तः एतस्यै भूम्यै शतं शतं प्रणामः। सुहासिनीं सुमधुर भाषिणीं सुखदां वरदां मातरं वन्दे मातरं वन्दे मातरं वन्दे मातरं वन्दे सार्जेण्टः वयं न वाञ्छामः युष्माकीना वसयुक्त गोलिका। What? You black Indian dog? किमुक्तवान्? गोलिकाया सुईकड़स्य निषेधं करोति। न ज्ञातवान् ग्रामालीं शालिग्राम एतस्मै आदेशाय निरस्तीकृतम्। जानामि तथा च इदमपि जानामि यत् किमर्थम् एकोनविंशतितमं सैन्यदलं निष्कासितम्। किं वाञ्छासि त्वं? मया निष्कपटतया विश्वसनीयतया च सेवा कृता। एतस्मिन् संयोगे यत् त्वं मयि राजद्रोहस्य आरोपम् आरोपितुं शक्नोषि यथा च अन्यस्य सैन्यदलस्य द्वाभ्याम् आरक्षकाभ्यां सह अभवत् 14 वर्षीयः कठोरः कारागारः। धिक्कारः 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 धिक्कारः।
शक्नुयात् एषस्य शूरवीरस्य वयं केशस्य नम्री भावितुं अभिनभावितुं दास्यामः धोम मंगल धोम गच्छन्तु स्वधर्म रक्षार्थं मम साहाय्यं ददतु। वीर सिपाही मंगल पांडे, वीर सिपाही मंगल पांडे ने बंदूक उठाई थी सबसे पहले जिसने दुश्मन पर गोली बरसाई थी। सबसे पहले जिसने दुश्मन पर गोली बरसाई थी, सबसे पहले जिसने दुश्मन पर गोली बरसाई थी। गूंज उठा फिर चप्पा चप्पा इनकलाब के नारों से धरती लहू लुहान हुई। सार्जेण्टं गोलिकां दत्त्वा मंगल पांडे स्वमपि गोलिकां मारितवान्। मंगल पांडे स्वस्य गोलिकानामृतः रुग्णालये तं प्रेक्षितवन्तः। अप्रैल मासे 8मे दिनाङ्के तं रज्जुपाशेन मृत्युम् अददात्। 21 अप्रैले ईश्वरी पांडे महोदयम् अपि रज्जुपाशेन मृत्युं दत्तम्। यतो हि तेन मंगल पांडे महोदयं बंधनाय निषेधः कृतः। तृतीय सैन्यदलं लाइट कैविलरी महाराष्ट्रम् एतस्य 85 सैनिकैः गोलिकानां विरोधे राजद्रोहः कृतः। 57 उत्तर अष्टादश ख्रीष्टाब्दस्य मई मासे 9 दिनाङ्के एतेषां कोर्ट मार्शल कारयित्वा सैन्यवस्त्राणाम् अवतारणं कारितवन्तः। मई मासे 10 दिनाङ्के एते एव सैनिकाः प्रथम स्वतंत्रता संग्रामस्य सूत्रधारा अभवन्। बंदे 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 एतद् घृणातु कमलपुष्पं परन्तु किमर्थं करणीयं किम्? मई मासस्य अन्तिम दिनाङ्के क्रान्तिः प्रारप्स्यते। तस्मिन् दिने रविवासरः अस्ति। अधिकांशतः आङ्ग्लां गिरिजागृहेषु स्थास्यन्ति। तस्मिन्नपि अतिक्रमणं करेत्। एकेन सहैव चैत्रशस्यस्य कोशेषु बहुधनानि स्थास्यन्ति। तस्मिन्नपि अतिक्रमणं करणीयम्। बालम् एतादृशमेव भविष्यति। एतदपि स्थिरा जाताः यत् सर्वाः सैन्यवाहिन्यः तथा च आरक्षकस्थानकं स्व स्व स्थानेषु तिष्ठन्तु। चिन्ता मास्तु। सावधानेन शृणु। हरे एते रोटी के स्वीकरोतु। एतादृशया एव सदोटिका निर्माय समीपस्थस्य गिरामेः प्रेष्यतु। तस्य करणीयं किम्? न रोटिका एव सूचिष्यन्ति। भारतदेशः इदानीं जागृतः। आङ्ग्लां दिवसः समाप्तः। आरक्षकेभ्यः सूचना प्रेषिता वा? आम्, सैन्यशिबिरेषु कमलपुष्पाणि भ्रामितानि। आम्, द्वे रोटी के स्वपार्श्वे स्थाप्य यदा शासकः याचिष्यते तदा ददातु। वंदे मातरम, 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 मातरम। मई मासस्य 31 दिनाङ्के बहु दूरे आसीत्। अधुना प्रतीक्षा कस्य? मई मासस्य 10 दिनाङ्के यूरोपियन काल्पनिके स्थगनम् अभवत्। सायंकाले लाइट कैविलरी लघुधैर्य सैन्यदलस्य तृतीयं सैन्यदलं कारागारेषु अत्याक्रमणं कारितवत्। मई मासस्य 10 दिनाङ्के सायंकाले 5 सेंट जॉन्स गिरिजागृहं महाराष्ट्रं सैन्यशिबिरस्य घण्टावदतः एव
कालीपल्टनस्य ओघडनाथ मन्दिरात् प्रथमः स्वतन्त्रता संग्रामः प्रारब्धः। लघु सैन्यदलस्य तृतीयं सैन्यदलं कारागारेषु अत्याक्रमणम् आक्रन्तवत्। एवञ्च बहु आङ्ग्लान् मृत्योः घट्टे तेषां भौम्यगृहेषु अग्निं योजितवन्तः। देशस्य वीराणां ये स्वतन्त्रतायाः प्रथमे युद्धे स्वप्राणान् समर्पितवन्तः। एषः युद्धः व्यर्थः न अभवत्। एतेन युद्धे एकः क्रान्तिः निर्मिता। एवञ्च 93 वर्षाणि यावत् स्वतन्त्रतायाः अग्निं प्रज्वलितवती। अद्य स्वतन्त्र भारत नागरिकस्य स्वाभिमानेन वयं सर्वं तान् सर्वान् महतः आत्मनः स्मरामः ये देशे स्वप्रियान् प्राणान् समर्पितवन्तः। मद्देशस्वजनाः यूयं कुरुताल्पं सजलं नेत्रं ये स्वधर्मार्थं हुतप्राणाः स्मरताल्पं तैः कृतत्यागम्। हे मद्देशस्वजनाः यूयं कुरुताल्पं सजलं नेत्रं ये स्वधर्मार्थं हुतप्राणाः स्मरताल्पं तैः कृतत्यागम्। हिमशैलो यदा क्षताक्तः पतितं चापदि स्वातन्त्र्यम् आश्वसितं